मम नाम प्राणानन्दरथः। अहम् आत्मानम् अस्मिन् संस्कृतसंसाधकसङ्घे संयोजयामि। आगामिनि दिने यः यः विषयः अत्र आलोचनारूपेण प्रस्थास्यते समुपस्थास्यते, अहमपि तस्मिन् विषये एव अंशग्रहणं कर्तुं योगदानं दातुम् इच्छामि। अतः मम सदस्यत्वं स्वीकर्तुम् अहम् अनुरोधं करोमि। अस्मिन् अवसरे अहम् एकं गीतं प्रस्तौमि गीतगोविन्दतः। गीतम् एवमेव अस्ति। रति सुखसारे गतम् अभिसारे मदन मनो हरवेशम्। रति सुखसारे गतम् अभिसारे मदन मनो हरवेशम्। न कुरुनितं विनि गमन विलम्बनम् न कुरुनितं विनि गमन विलम्बनम् अनुसरतं हृदय एषम्। रति सुखसारे गतम् अभिसारे मदन मनो हरवेशम्। नाम शमेतम् कृतशं केतं वादयते मृदुवेणुं। नाम शमेतं कृतशं केतं वादयते मृदुवेणुं। बहुमनुते ननु ते तनुसङ्गति पवनचरितमपि रेणुं। धीरशमीरे यमुनतीरे वसति वने वनमणि। पीनपयोधर परिसरमर्दन पीनपयोधर परिसरमर्दन चञ्चलकर युगसारी। धीरशमीरे यमुनतीरे वसति वने वनमणि। पीनपयोधर परिसरमर्दन चञ्चल करयुगसारी। चञ्चल करयुगसारी चञ्चल करयुगसारी। अयं मम प्रथमप्रयासः अस्ति, न तु सम्यक्तया अभवत्। अस्तु एव, नमस्ते। जयतु संस्कृतं, जयतु भारतं। नमो नमः।